श्री शिवानंद लहरी 11th श्लोक वटुर्वा गेहि वा वटुर्वा गेहि वा यतिरपि जटी वा तदितरो यतिरपि जटी वा तदितरो वटुर्वा गेहि वा यतिरपि जटी वा तदितरो नरो वा यः कश्चित् नरो वा यः कश्चित् भवतु भव किं तेन भवति भवतु भव किं तेन भवति यदीयं हृत्पद्मं यदीयं हृत्पद्मं यदि भवदधीनं पशुपते यदि भवदधीनं पशुपते यदीयं हृत्पद्मं यदि भवदधीनं पशुपते तदीयस्त्वं शम्भो तदीयस्त्वं शम्भो भवसि भवभारं च वहसि भवसि भवभारं च वहसि तदीयस्त्वं शम्भो भवसि भवभारं च वहसि वटुर्वा गेहि वा यतिरपि तदितरो नरो वा यः कश्चित् भवतु भव किं तेन भवति यदीयं हृत्पद्मं यदि भवदधीनं पशुपते तदीयस्त्वं शम्भो भवसि भवभारं च वहसि वटुर्वा गेहि वा यतिरपि जटी वा तदितरो नरो वा यः कश्चित् भवतु भव किं तेन भवति यदीयं हृत्पद्मं यदि भवदधीनं पशुपते तदीयस्त्वं शम्भो भवसि भवभारं च वहसि नेक्स्ट गुहायां गेहे वा गुहायां गेहे वा बहिरपि वने वाद्रिशिखरे बहिरपि वने वाद्रिशिखरे गुहायां गेहे वा बहिरपि वने वाद्रिशिखरे जले वा वह्नौ वा जले वा वह्नौ वा वह्नौ वा वसतु वसतेः किं वद फलम् वसतु वसतेः किं वद फलम् सदा यस्यैवान्तः करणमपि सदा यस्यैवान्तः करणमपि शम्भो तव पदे सदा यस्यैवान्तः करणमपि शम्भो तव पदे
This third line we have to chant without taking breath in the middle. Let us practice. Sada yasyaivaantah karanamapi shambho tava pade sthitam chedyogosau स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी स च परमयोगी स च सुखी स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी. Let us practice. गुहायां गेहे वा बहिरपि वने वाद्रिशिखरे जले वा वह्नौ वा वसतु वसतेः किं वद फलम्. सदा यस्यैवान्तः करणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी. गुहायां गेहे वा बहिरपि वने वाद्रिशिखरे जले वा वह्नौ वा वसतु वसतेः किं वद फलम्. सदा यस्यैवान्तः करणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी. नेक्स्ट. असारे संसारे असारे संसारे निज भजन दूरे जडधिया निज भजन दूरे जडधिया. असारे संसारे निज भजन दूरे जडधिया भ्रमन्तं मामन्धं भ्रमन्तं मामन्धं परमकृपया पातु मुचितम् परमकृपया पातु मुचितम्. भ्रमन्तं मामन्धं परमकृपया पातु मुचितम्. मदन्यः को दीनः मदन्यः को दीनः तव कृपण रक्षाति निपुणः तव कृपण रक्षाति निपुणः. मदन्यः को दीनः तव कृपण रक्षाति निपुणः. त्वदन्यः को वा मे त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते त्रिजगति शरण्यः पशुपते. त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते. असारे संसारे निज भजन दूरे जडधिया भ्रमन्तं मामन्धं परमकृपया पातु मुचितम्. मदन्यः को दीनः तव कृपण रक्षाति निपुणः. त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते. असारे संसारे निज भजन दूरे जडधिया भ्रमन्तं मामन्धं परमकृपया पातु मुचितम्.
मदन्यः को दीनः तव कृपणरक्षाति निपुणः त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते। नेक्स्ट प्रभुस्त्वं दीनानां प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते खलु परमबन्धुः पशुपते। प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषाम् अपि किमुत बन्धुत्वमनयोः अपि किमुत बन्धुत्वमनयोः प्रमुख्योऽहं तेषाम् अपि किमुत बन्धुत्वमनयोः त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषाम् अपि किमुत बन्धुत्वमनयोः त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषाम् अपि किमुत बन्धुत्वमनयोः त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः। नेक्स्ट उपेक्षा नो चेत् किम् न हरसि भवध्यानविमुखाम् उपेक्षा नो चेत् किम् न हरसि भवध्यानविमुखाम् दुराशा भूयिष्ठाम् विधिलिपिमशक्तो यदि भवान् शिरस्तद्वैधात्रम् न खलु सुवृत्तं पशुपते शिरस्तद्वैधात्रम् न खलु
सुवृत्तं पशुपते कथं वा निर्यत्नं करनखमुखे नैव लुलितम् कथं वा निर्यत्नं करनखमुखे नैव लुलितम् उपेक्षा नो चेत् किं न हरसि भवध्यानविमुखां दुराशा भूयिष्ठां विधिलिपिमशक्तो यदि भवान् शिरस्तद्वैधात्रं न खलु सुवृत्तं पशुपते कथं वा निर्यत्नं करनखमुखे नैव लुलितम् उपेक्षा नो चेत् किं न हरसि भवध्यानविमुखां दुराशा भूयिष्ठां विधिलिपिमशक्तो यदि भवान् शिरस्तद्वैधात्रं न खलु सुवृत्तं पशुपते कथं वा निर्यत्नं करनखमुखे नैव लुलितम्. Let us practice. वटुर्वा गेही वा यतिरपि जटी वा तदितरो नरो वा यः कश्चित् भवतु भव किं तेन भवति यदीयं हृत्पद्मं यदि भवदधीनं पशुपते तदीयस्त्वं शम्भो भवसि भवभारं च वहसि गुहायां गेहे वा बहिरपि वने वाद्रिशिखरे जले वा वह्नौ वा वसतु वसतेः किं वद फलम् सदा यस्यैवान्तःकरणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी असारे संसारे निजभजन दूरे जडधिया भ्रमन्तं मामन्धं परमकृपया पातुमुचितम् मदन्यः को दीनः तव कृपणरक्षाति निपुणः त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषाम् अपि किमुत बन्धुत्वमनयोः त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः उपेक्षा नो चेत् किं न हरसि भवध्यानविमुखां दुराशा भूयिष्ठां विधिलिपिमशक्तो यदि भवान् शिरस्तद्वैधात्रं न खलु सुवृत्तं पशुपते कथं वा निर्यत्नं करनखमुखे नैव लुलितम्.